गुरुभ्यो नमः। हरे ओम। भर्ता जन्मयमाना विभर्ति एको देव बहुधा निविष्टः यदा भारं तन्द्रयते स भर्तुम् विधाय भारं पुनरस्तमेति तमेव मृत्युमृदन्तमाहुः तं भर्तारन्तं गोप्तारमाहुः स भृदाभ्रियमाना बिभर्ति येनं वेद सत्येन भर्तुम् सद्यो जातमुदजहात्येषः उत जरन् तन्न जहात्येकम् उत महोरेकमहर्जहार अतन्द्रो देवः सदमेव प्रार्थः यस्तद्वेदयत आबभूव सन्धां च यागुं सन्दधे ब्रह्मणैषः रमते तस्मिन्नुत जीर्णे शयाने नैनं जहाज्जः सुपूर्व्येषु त्वामाप अनुसर्वाश्चरन्ति जानतीः वत्सं वयसा पुनानाः त्वमर्तिकं हव्यवाहकं समिन्थे त्वं भर्ता मातरिश्वा प्रजानाम् त्वं यज्ञस्तमु वेमासि सोमः तव देवाहवमायन्ति सर्वे त्वमेकासि महोननु प्रविष्टः नमस्ते अस्तु सुहवामयेधि नमावामस्तु शृणुतगुं भवं मे प्राणापानावजिरगुं सञ्चरन्तौ ह्वयामि मां ब्रह्मणातूर्थमेतम् यो मां द्वेष्टितं च हितं युवाना प्राणापानौ संविधानौ च हितम् अमुष्यासु नामासङ्गसाधाम् तं मे देवा ब्रह्मणा संविधानौ वधाय दत्तन्त महगुम्भनामि असज्जानसतापभूव यञ्जानस उगोप अस्य यदा भारं तन्द्रयते स भर्तुम् परास्य भारं पुनरस्तमेति तद्वै त्वं प्राणाभवः महान् भोगः प्रजापतेः भुजः करिष्यमानः यद्देवान् प्राणयो नमः ॐ।